अथ षट्षष्टितमोऽध्यायः। श्रीशुक उवाच। नन्दव्रजं गते रामे करुषाधिपतिर्नृप वासुदेवोऽहमित्यज्ञो दूतं कृष्णाय प्राहिणोत्। त्वं वासुदेवो भगवानवतीर्णो जगत्पतिः इति प्रस्तोभितो बालेर्मेन आत्मानमच्युतम्। दूतं च प्राहिणोन्मन्दः कृष्णाया व्यक्तवर्त्मने द्वारकायां यथा बालो नृपो बालकृतो बुधः। दूतस्तु द्वारकामेत्य सभायामास्थितं प्रभुं कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत्। वासुदेवोऽवतीर्णोऽहमेक एव न चापरः भूतानामनुकम्पार्थं त्वं तु मिथ्याभिधां त्यज। यानि त्वमस्मचिन्नानि मौढ्याद् बिभर्षि सात्वत त्यक्त्वैहि मां त्वं शरणं नो चेत् देहि ममाहवम्। श्रीशुक उवाच। कथनं तदुपाकर्ण्य पौण्ड्रकस्याल्पमेधसः उग्रसेनादयः सभ्या उच्चकैर्जहसुस्तदा। उवाच दूतं भगवान् परिहासकथामनु उत्सृक्ष्ये मूढचिह्नानि येस्त्वमेवं विकथसे। मुखं तदपिधायाज्ञ कङ्कगृध्रवटैर्वृतः शयिष्यसे हतस्तत्र भविता शरणं शूनाम्। इति दूतस्तदाक्षेपं स्वामिने सर्वमाहरत्। कृष्णोऽपि रथमास्थाय काशीमुपजगामः। पौण्ड्रकोऽपि तदुद्योगमुपलभ्य महारथः अक्षौहिणीभ्यां संयुक्तो निश्चक्राम पुराद्रुतं। तस्य काशीपतिर्मित्रं पार्ष्णिग्राहोऽन्वयान्नृप। अक्षौहिणीभिस्तिसृभिरपश्यत् पौण्ड्रकं हरिः। शङ्खार्यसि गदाशारङ्ग श्रीवत्साद्युपलक्षितं बिभ्राणं कौस्तुभमणिं वनमाला विभूषितं। कौशेयवाससि पीते वसानं गरुडध्वजम् अमूल्यमौल्याभरणं सुरन्मकरकुण्डलम्। दृष्ट्वा तमात्मनस्तुल्यवेषं कृत्रिममास्थितं यथा नटं रङ्गगतं विजहास वृषं हरिः। शूलैर्गदाभिः सदृष्टिप्रासतोमरैः असिविपट्टिशैर्बाणैः प्राहरन्नरयो हरिम्। कृष्णस्तु तत्पौण्ड्रककाशिराजयोर्बलं गजस्यन्दनवाजिपत्तिमत्। गदासि चक्रेषु विरार्दयद्वृषं यथा युगान्ते हुतभुक् पृथक् प्रजः। आयोधनं तद्रथवाजिकुञ्जर विपत्खरोष्ट्रैररिणावखण्डितैः। बभौचितं मोदवहं मनस्विनामाक्रीडनं भूतपतेरिवोल्बणम्। अथाह पौण्ड्रकं शौरेर्भो पौण्ड्रकयद्भवान् दूतवाक्येन मामाह तन्यस्त्राण्युत्सृजामि ते। त्याजयिष्ये विधानं मे यत्त्वयाज्ञा वृषादृतं। व्रजामि शरणं तेऽद्य
यदि नेष्यामि संयुगम् इति क्षिप्त्वा शितिर्बाणैर्विरथीकृत्य पौण्ड्रकम् शिरोवृश्चत्रथाङ्गेन वज्रेणेन्द्रो यथा गिरेः तथा काशीपतिक्काया शिर उत्कृत्य पत्रिभिः न्यपातयत् काशीपुर्यां पद्मकोशमिवानिलः एवं मत्सरिणं हत्वा पौण्ड्रकं ससखं हरिः द्वारकामाविशत्सिद्धेर्गीयमानकथामृतः स नित्यं भगवद्ध्यानप्रध्वस्ताखिलवन्दनः बिभ्राणश्च हरेराजन् स्वरूपं तन्मयोऽभवत् शिरःपतितमालोक्य राजद्वारे सकुण्डलम् किमिदं कस्य वा वक्त्रमिति संशिशिरे जनः राज्ञः काशीपतिर्ज्ञात्वा महिष्यपुत्रबान्धवः पौराश्च हता राजन् नाथनाथेति प्रारुदन् सुदक्षिणस्तस्य सूतः कृत्वा संस्थाविधिं पितुः निहत्य पितृहन्तारं यास्याम्यपचितिं पितुः इत्यात्मना विसन्धाय सोपाध्यायो महेश्वरम् सुदक्षिणोर्चयामास परमेण समाधिना प्रीतो विमुक्ते भगवांस्तस्मै वरमदाद्भवः पितृहन्तृवधोपायं सवौरे वरमीप्सितम् दक्षिणाग्निं परिचर ब्राह्मणे सममृत्विजम् अभिचारविधानेन स चाग्निः प्रमथैर्वृतः सादेष्यति सङ्कल्पमब्रह्मण्ये प्रयोजितः इत्यादिष्टस्तथा चक्रे कृष्णाया विचरन् वृति ततोऽग्नेरुत्थितकुण्डान्मूर्तिमानतिभीषणः तप्तताम्रशिखाश्मश्रूरङ्गारोद्गारिलोचनः दंष्टोग्र भ्रूकुटीदण्ड कठोरास्य स्वजिह्वया आलिहन् तृक्किणीनग्नो विदुन्वौ स्त्रिशिखं ज्वलन् पद्भ्यां तालप्रमाणाभ्यां कम्पयन्नवनीतलं सोऽभ्यदावत्पृतो भूतैर्द्वारकां प्रदहन् दिशः तमाविचारदहनमायान्तं द्वारकौकसः विलोक्य तत्र सुसर्वे वनदाहे मृगायथा अक्षयसभायां क्रीडन्तं भगवन्तं भयातुरः त्राहि त्राहि त्रिलोकेश वन्ये प्रदहतः पुरम् श्रुत्वा तज्जनवैक्लव्यं दृष्ट्वा स्वानां च साध्वसं शरण्य